उदात्तत्वं कुत्रापि स्वयं न राजते। उदात्तत्वमपि कुत्रापि स्वयं न राजते। कः राजते इत्युक्ते अकारादिः राजते। अकारादिः राजते। तद्धर्मः अनुनासिकत्वं वा उदात्तत्वं वा अथवा विवृतत्वं वा इत्यादिकं सर्वमपि स्वरस्य धर्मः। एकं धर्मभेदं प्रस्तुत्य पुनः अकारे भेदाः इति व्यवहारः। एवञ्च अनुदात्तः नाम कश्चन वर्णधर्मः। इदानीं शास्त्रीयः अनुदात्तः इति गृह्यते तर्हि वर्णधर्मः नाम वर्णधर्मः गृह्येत। वर्णः इत्युक्ते अल् वर्णसामान्यम् अन्तर्भूतः। एवञ्च इदानीं वर्णः इत्युक्ते अनुदात्तः नाम स्वरः। वदेयम् उत्तमं। वर्णः नाम किं वदेयम् इत्युक्ते वर्णः स्वरः अपि वर्णः स्वरः अपि वर्णः स्वरः अपि वर्णः वर्णाः बहुविधाः। बहुविधेषु वर्णेषु स्वराः अपि अन्यतमाः। एवं खलु। वर्णः इत्युक्ते सामान्यरीत्या एवं गृह्येरन् एकाच् तदेव एकाच्युत् एकवर्ण इति पदस्य अच् इति पर्यायः अर्थः इति गतकक्षायां वयं दृष्टवन्तः। यद्यपि तत्र वर्णशब्दः अस्ति परन्तु तत्रत्यस्य वर्णशब्दस्य अजर्थे तात्पर्यम् इति स्वीकार्यम्। तस्य स्पष्टता पदमञ्जरी व्याख्याने सम्यक् लभ्यते। इदानीं पदमञ्जरी व्याख्यानम् अत्रैव पठन्तु, भवतां सर्वेषां स्पष्टता भविष्यति। एतस्मिन् अयमेव विचारः अस्ति, परन्तु इतोपि किञ्चित् वाक्यान्तरीकरणं कृत्वा स्पष्टतया निरूपितमस्ति पदमञ्जर्यां। पुस्तकं भवति चेत् उत्तमम्। पारिभाषिके तु स्पष्टं खलु। इदमेव गतकक्षायाम् अस्माभिः स्पष्टतया दृष्टम्। इण् गतौ इक्स्मरणे इङ् अध्ययने इत्यादिषु अनुबन्धलोपानन्तरम् इ इति वर्णः लभ्यते। स एव वर्णः अत्र गृह्येत। अनुदात्तः कः इत्युक्ते इ रूपः अनुदात्तः। अन्यत्र अक् इति धातुः नास्ति। यदि स्यात् तर्हि इक् इति। यदि अक् इति अङ् इति धातुः स्यात् तदा अङ्गादीनामेव स्मरणम् इति वक्तुं शक्यते। न सन्ति। इक् इन्द् इङ् इत्यादि धातवः सन्ति। एवम् उक्कु उण् इत्यपि धातुः नास्ति। समुदायरूपाणां पचि प्रभृतीनां पचि इत्यादयः समुदायः कीदृशाः? अज्झल् समुदायरूपाः। अज्झल् समुदायेपि अनुदात्तत्वम् अस्ति। पचुष्पाके इत्यस्ति।
डुपचश् इत्यत्र पकारोत्तरक्ति अकारः अन्तात्तत्वेन प्रतिज्ञातः। अतः अयं धातुः कीदृशः इत्युक्ते अनित् धातुः, अतः पक्ता इति भवति रूपम्। स्पष्टं खलु? यदि बहुव्रीहिः नाङ्गीक्रियेत तर्हि पारिभाषिकम् अनुदात्तत्वं गृहीतं स्यात्। यदि पारिभाषिकम् अनुदात्तत्वं गृहीतं भविष्यति, एकः वर्णः एव यत्र धातुसंज्ञां लब्ध्वा अनुदात्ततां लभते तादृशः धातुरेव अनिट् भवति इत्यर्थः स्यात्। तथा सति इण् गतो इण् अध्ययने इत्यादि धातुः अनुदात्तः भवति, पच् इत्यादयः धातवः अनुदात्तः नाम अनिट् धातवः नैव स्युः। इदानीं एतावता तत् सम्पन्नम्। अग्रे पठ्यताम्। अग्रे कश्चित् भागः अवशिष्टः। ततश्च यदि पच् इत्यत्र अकारः अनुदात्तः चेदपि अत्र पारिभाषिकमेव स्वीकृत्य प्रजादीनां ग्रहणं न भवति इत्युच्यते, तदा धातुपाठे प्रतिज्ञया कथनं व्यर्थं भवति। किम् अन्यत् प्रयोजनं किमपि नास्ति। यदि किञ्चित् अन्यत् प्रयोजनं स्यात् तद् भवति। अन्यत् किम्? अनुदात्तपाठस्य इडागमः वा इडागम निषेधः वा प्रयोजनम्। अनुदात्तत्वस्य अनुदात्त इत्यस्य परस्मैपद आत्मनेपदादिकं प्रयोजनं। केवल एतदुभयं विना अन्यद् अनुदात्तपाठस्य प्रयोजनं नास्ति। अनुदात्तः भूत्वा इदपि भवति, अनुनासिकोऽपि भवति, अनुनासिकः भूत्वा अनुदात्तोऽपि भूत्वा इदपि भवति, तर्हि सः इत्संज्ञां लभते इति कृत्वा पुनः अनुदात्तिगत आत्मनेपदमित्यनेन आत्मनेपदपरस्मैपदव्यवस्थायां तद् उपकरोति। इदानीं तदपि नास्ति इति कृत्वा धातुपाठे तेषां प्रतिज्ञानं व्यर्थं भविष्यति। प्रतिज्ञानम् इत्युक्ते प्रतिज्ञया कथनम्। इदानीम् इमे अनुदात्ताः इति धातुपाठे प्रतिज्ञया यत् कथितं तत् सर्वं निष्प्रयोजनं भविष्यति। एवं खलु? एवञ्च न्यासे पदमञ्जर्यां च अथवा इति पक्षभेदः उक्तः। अथवा पदमञ्जर्याम् अत्र पुनः पक्षान्तरं नाम तस्यैव अर्थस्य नाम अनुदात्तपदेन अनुदात्तसमुदायः स्वीकर्तव्यः इति स्पष्टतया बहुव्रीहिम् अनाश्रित्य उच्यते। कथम् इत्युक्ते अनुदात्ताच्त्वात् नाम अनुदात्तः नाम अच् यस्य सः अनुदात्ताच्कः तस्य अनुदात्ताच् तस्य धर्मः अनुदात्ताच्कत्वम्। तस्मात् अनुदात्ताच्कत्वात् पच् इत्यादि समुदायः अस्ति अस्ति अत्र अस्ति एवम्। द्वौ इत्युक्ते कौ तस्य तत्र इदमेव प्रमाणम्। अग्रे उच्यते अनुदात्तं पदमेकम् एकम् अनुदात्तं भवति तर्हि नाम एकस्य उदात्तत्वं भवति तर्हि अन्येषाम् अनुदात्तत्वं भविष्यति, अन्येषां सर्वेषाम् अनुदात्तत्वं भविष्यति। इदानीम् अत्र एवं स्वायत्तत्वम् उच्यते चेदपि तत्र कश्चन भागः उदात्तः अपरः भागः अनुदात्तः। एवं
अयं स्वरितो भवति तित् स्वरितो भवति इत्युच्यते तत्र किं भवति प्रथमभागः उदात्तः द्वितीयभागः अनुदात्तः इति लभ्यते एवं परन्तु सूत्रक्रमेण यस्य उदात्तो वा स्वरितो वा उच्यते तं परित्यज्य इतरे सर्वेपि अनुदात्ताः भवन्ति इत्येव अर्थः तत्र विपरीतपत्तिः नास्ति एवं च अत्र किं जातं भवन्ति इदानीम् अत्र अचद्वयम् अस्ति अस्ति एकः अनुदात्तः इति कृत्वा अपरेण अनुदात्तेनैव भाव्यम् इति राजाज्ञा नास्ति उदात्तोऽपि भवितुमर्हति परन्तु धातुस्वरः अन्तोदात्तस्वरः भवति वस्तु सामान्यतया धातुः अन्तोदात्तः भवति धातुः अन्तोदात्तः उत्सर्गतया सर्वोऽपि धातुः अन्तोदात्तो भवति अयम् उत्सर्गस्वरः एवं च अत्र किं वक्ष्यते इत्युक्ते अस्मिन् सूत्रे एका च उपदेशे अनुदात्तात् इत्यत्र अनुदात्तपदेन अनुदात्त अच्कसमुदायः ग्राह्यः पच् इत्यादिः एवं कथनेन किं जातम् अत्र पारिभाषिकमेव अनुदात्तत्वं स्वीकृतं समुदायः अपि आश्रितः स्पष्टं अनुदात्ताच्कसमुदायः इत्युक्ते अनुदात्तः अच् एक एव अनुदात्तः इति इदानीं पारिभाषिकमेव अनुदात्तत्वम् अङ्गीकृतं परन्तु समुदायः नाम कथञ्चित् लक्षणया प्राप्तः कथं लक्षणया इत्युक्ते अनुदात्तं पदमेकवर्ज्यम् इति सूत्रमस्ति इदानीम् अनुदात्तं पदमेकवर्ज्यम् इत्यत्र पदमित्यस्य विशेषणम् अनुदात्तमिति पदम् अनुदात्तं कथं भवति इत्युक्ते अनुदात्तवत् अनुदात्तपदेन अनुदात्तवत् समुदायरूपं ग्राह्यम् अनुदात्तः कथमपि पदं न भवति स्वीकर्तव्यम् इति अथवा पक्षे यथा अनुदात्तं पदमेकवर्ज्यम् इत्यत्र अनुदात्तपदेन अनुदात्ताच्कसमुदायः स्वीकृतः एवम् अत्रापि एकाचोपदेशे अनुदात्तात् इत्यत्रापि अनुदात्तपदेन अनुदात्ताच्कसमुदायः स्वीक्रियते तेन पचादीनामपि ग्रहणं भविष्यति अतः तेषां पाठः व्यर्थो न भवति न्यासे किमुक्तं अवश्यं शास्त्रीयपाठः नाङ्गीकर्तव्यः बहुव्रीहिरेव स्वीकर्तव्यः इति प्रतिज्ञा अत्र तदुक्त्वा शास्त्रीयपाठे क्लेशमपि प्रदर्श्य प्रकारान्तरेण शास्त्रीयपाठाश्रयणेनापि क्लेशो नास्ति इति किञ्चित् परिचितम् अयं नाम उभयत्रापि समानः अंशः अग्रेपि पुनः विचारः मदा नागच्छति अग्रे द्रक्ष्यताम् एतावता सर्वेषां स्पष्टमिति मन्ये एतावत्पर्यन्तम् अस्माभिः किं चिन्तितम् इत्युक्ते उचितं यदि गभीरो विचारो भवति तर्हि पश्यामि अयं विचारः सिद्धान्तकौमुद्यां मूले आगच्छति एवम् अत्र एकाच पदेन भवतीभिः समुदायः आश्रितः बहुव्रीहिणा
एवं खलु एकः अच्युः यस्य अस्ति एकादित्यस्य प्रयोजनं तद् भवितुमर्हति परन्तु तस्य विवरणम् अन्यया रीत्या अग्रिमग्रन्थेषु व्याख्यायते एकाचित्यस्य वस्तुतः एकाचित् मास्तु नाम अचः उपदेशान्तात् इति अचः इत्येव पर्याप्तम् तत्सर्वमपि अग्रिमग्रन्थेषु आगच्छति अत्र काशिकामूले नास्ति ज्ञातपरमञ्जलयोः कश्चन स्पर्शः क्रियते अग्रिमग्रन्थेषु अयं विचारः पुनः आगच्छति इदानीम् एकाचः भवतु अग्रिमकक्षासु तद् द्रक्ष्यम पश्येम क्षम्यताम् अग्रिमकक्षासु तत् पश्येम अद्य प्रायः तत् न सम्भवति अद्य न्यासमूले एव प्रायः तीर्णः भविष्यामः न ज्ञायते स्वीकर्तुं शक्यते एवञ्च इदानीं न्यासमनुसरामः स्वीकृत्य एवं नाम प्रथमम् एकाचित्यस्य नाम उपदेशे इति विशेषणमिति प्रथमम् उक्तम् इदानीम् अन्तात्तः इत्यपि उपदेशे अन्तात्त इत्यस्यापि उपदेशे इत्येव विशेषणम् एवञ्च उपदेशे इति उभयोः विशेषणं तदेव मध्यमनिन्यायः इति कश्चन न्यायः अङ्गीक्रियते अन्यत्र अयं न्यायः उक्तः मध्यमनि एका च उपदेशे अनुदात्तात् इति सूत्रम् एका च उपदेशे इति पदं मध्ये अस्ति पूर्वम् एकाचः इत्यस्ति अनन्तरम् अनुदात्तात् इत्यस्ति अतः मध्ये विद्यमानः उपदेशशब्दः उभयोः विशेषणं भवति मध्यमनिन्यायत्वेन नाम मध्ये विद्यमानः मनिः उभयोः पार्श्वयोः यथा प्रकाशं नाम करोति तद्वत् मध्ये विद्यमानम् उपदेशे विशेषणम् उभयोः अन्वयं लभते तेन उपदेशे यः एकाच् व्यतिकरणविशेषणं विशेषणमित्युक्ते अवगतं भवतीनां प्रश्नः अवगतः विशेषणमिति पदेन भवतीभिः समानाधिकरणविशेषणमेव विशेषणमिति मन्यते इति मन्ये तथा नास्ति खलु विशेषणं व्यतिकरणविशेषणं समानाधिकरणविशेषणम् उभयमपि भवति इदानीम् उपदेशे इति व्यतिकरणविशेषणं व्यतिकरणविशेषणे एका एव विभक्तिः एकमेव वचनम् इति न्यायः न प्रसरति व्यतिकरणविशेषणमेव इदं सर्वं क्रियायाम् अन्वेति उपदेशे नाम उपदेशे एकाचः एवं अनुदात्तात् इत्येतत् सर्वमपि क्रियायाम् अन्वेति प्रधानक्रियायाम् अन्वेति कथं क्रियायाम् अन्वेति एकाचः धातोः अनुदात्तात् परस्य बलाद्याद्धातुकस्य इन् न भवति इति वाक्यार्थः इदानीम् इन् न भवति इति क्रिया तत्र क्रियायाम् इमानि सर्वाणि नाम अन्वयं प्राप्नुवन्ति तत्र
उपदेशे इति नाम अनुदात्तात् इत्येतत् अन्वयपूर्वकम् अन्वयं प्राप्नोति इत्यर्थः। तदेव व्यधिकरणविशेषणं। समानाधिकरणविशेषणं नाम साक्षात् तदेव तेन साकं सम्बद्धं सः अन्वयं प्राप्नोति। इदानीम् एकम् उदाहरणं वदामि, तदा भवतां इतोपि स्पष्टं भवेत्। अहं रात्रौ भोजनं करोमि, अहं रात्रौ भोजनं न करोमि, उभयमपि स्वीकुर्वन्तु। इदानीम् अहं रात्रौ भोजनं न करोमि इत्यनयोः वाक्ययोः क्रिया करणक्रिया, करणक्रियायाम् अधिकरणं रात्रिः। इदानीं मम रात्रेश्च अन्वयः नास्ति, मम रात्रेश्च अत्र अन्वयः नास्ति, रात्रेः क्रियायां च अन्वयः अस्ति। अतः अत्र रात्रौ इति व्यधिकरणविशेषणम् इति वक्तुं न शक्नुमः। परन्तु क्वचित् इदानीम् इट् न भवति इत्युक्ते उपदेशे इति सप्तम्यन्तमस्ति, उपदेशे इट् न भवति इति वाक्यं साकच्छते वा? अतः उपदेशे इति कुत्र अन्वयति? एकाचः इत्यत्र अन्वयति, अनुदात्तात् इत्यत्र अन्वयति। एवञ्च व्यधिकरणविशेषणत्वेन अन्वयं प्राप्य तत् क्रियायाम् अन्वयति। नाम सामान्य सप्तम्यन्तं सर्वमपि व्यधिकरणविशेषणमिति न चिन्तयामः। सप्तम्यन्तं क्रियायाम् अन्वयति, सर्वाणि कारकाणि क्रियायाम् अन्वयं लभन्ते, अतः तत् कारकं भवति। परन्तु एवं यत्र विशेषणानि एवं भूतानि भवन्ति तत्र साक्षात् क्रियायाम् अन्वयः न भवति। नाम एतत् कारकसम्बन्धद्वारा तत्र क्रियायाम् अन्वयं प्राप्नोति इति वदेमः। अतः व्यधिकरणविशेषणमिदं भवति इति स्वीकृत्य एवम् उच्यते। विशेषणम् उभयविशेषणम् इति पदेन व्यधिकरणविशेषणम् इति अस्माभिः ज्ञातव्यम्। एवम् अत्रैव काचिकाम्बूलेव आविष्क्रियते। अन्ते उक्तं खलु लनिष्यते, नाम लनिष्यति भविष्यति इत्यत्र, एवं कर्ता हर्ता इत्यत्र लनिष्यति भविष्यति इत्यत्र अधिव्याप्तिः, कर्ता हर्ता इत्यत्र अव्याप्तिः। एतद् उभयवारणाय उपदेशे इति उभयोः अन्वयत्वेन अस्माभिः स्वीकर्तव्यं भवति इति उक्तं। प्रायः प्रगतकक्षायां वा गतकक्षायां वा अस्माभिः दृष्टम्। एवं तदेव अग्रे आविष्करिष्यति इति अत्र न्यासे उक्तम्। विकरणप्रत्ययः लुटं निमित्तीकृत्य तिप्पागतः, तं तिपं निमित्तीकृत्य पुनः स्या आगतः। भवतु लुटं निमित्तीकृत्य वा स्यः आगतः। इदानीं तिप् प्रत्ययः नाम प्रत्ययस्वरः अस्ति, एवं स्या इत्यस्यापि प्रत्ययस्वरः अस्ति। एवञ्च प्रत्ययस्वरः कः भवति इत्युक्ते नाम आद्युदात्तः भवति। नाम प्रत्यये परे आद्युदात्तः भवति इत्युक्ते लु इत्यत्र नाम एकं क्षणं लु धातुः वस्तुतः अर्धोदात्तः, लु इत्यत्र तत्र अन्तात्तत्वं नास्ति इति कृत्वा इडागमः भवति, ललिता इत्यादिकं सिद्ध्यति। परन्तु यदा प्रत्ययः क्रियते तदा प्रत्ययनिमित्तीकृत्य प्रत्ययस्य आद्युदात्तत्वं भवति। तेन अनुदात्तं परमेकवचनम् इत्यनेन प्रत्ययभागं परित्यज्य सर्वेषामपि अनुदात्तत्वं भविष्यति। प्रत्ययभागं परित्यज्य सर्वेषाम् अनुदात्तत्वं भविष्यति। तर्हि लु इत्यत्र ऊकारः अपि अनुदात्तः इदानीं जातः। अनुदात्तः भवति तर्हि अयम् अनुदात्तः इति कृत्वा तस्मात् परस्य स्य इत्यस्य इडागमनिषेधः स्यात्। उपदेशे इत्यभावे प्रत्ययाद्युदात्तः इति उच्यते।
स्या इति उदात्तः प्रत्ययस्वरः खलु प्रत्ययस्वरः उदात्तः तं परित्यज्य अन्ये अनुदात्ताः भवन्ति यस्य स्या इति उदात्त एव तद्विहाय अन्ये अनुदात्ताः भवन्ति इति कृत्वा लु इत्यत्र लुकारः अनुदात्तः जातः तदेव अत्र न्यासे अस्मिन् विषयः धातुस्वरेण तदेव धातुस्वरेण लु उदात्तः औत्सर्गिकः धातुः सर्वोऽपि उदात्तो भवति उदात्तान्तो भवति अन्तोदात्तो भवति कथं वा अतः लु धातुः उत्सर्गतया अन्तोदात्तः परन्तु यदा प्रत्ययस्वरः भवति तदा प्रत्ययस्वरद्वारा प्रकृतिस्वरः परिवर्तते तेन इतः परम् उदात्तोऽपि इदानीम् अन्तात्तो जायते तदेव स्वरादेशः अपि अवश्यम् अस्ति स्वरादेशः इत्युक्ते धर्मपुरस्कारेण नूतनधर्ममतः आदेशः अन्तात्तत्वं नूतनधर्मः तद्वान् ऊकारः भवति इति वदेम अन्तात्तत्ववान् ऊकारो भवति एकस्य उदात्तत्वं तिष्ठति अन्येषां सर्वेषाम् अनुदात्तत्वं भवति अयमपि औत्सर्गिकः नियमः अस्य पुनः अपवादाः सन्ति एकस्य उदात्तत्वं वा स्वरितत्वं वा उच्यते ततः अस्माभिः पठनीयानि कुत्रापि केवलम् आश्रमेषु कैश्चित् वैदिकैः पठ्यन्ते एवम् आश्रमेषु कैश्चित् नाम इमे स्वरविशेषाः पठ्यन्ते अन्यत्र कुत्रापि सिलेबस् मध्ये अपि नास्ति इदानीं सिलेबस् सर्वत्रापि इतोपि संस्कृतम् अत्यन्तं दुःखस्य विषयः सर्वत्रापि संस्कृतविश्वविद्यालयेषु सिलेबस् सङ्कोचितं महता नाम मम अध्ययनवेलायां कथमासीत् कौमुदी इत्युक्ते आरम्भात् कारकान्तभागः सर्वात्मनः आसीत् मध्ये अव्ययप्रकरणं किञ्चित् नासीत् अव्ययप्रकरणं नासीत् हलन्तशब्दाधिकारः नासीत् मम अध्ययनवेलायां सर्वोऽपि हलन्तशब्दाधिकारः अपि आसीत् हलन्तस्त्रीलिङ्ग हलन्तनपुंसकलिङ्गशब्दाधिकारः नासीत् एवं हलन्तस्त्रीलिङ्ग हलन्तनपुंसकलिङ्गशब्दाधिकारः नासीत् अव्ययप्रकरणं नासीत् इदम् उभयमपि नासीत् मम अध्ययनवेला इदानीं किं जातम् इदानीम् अजन्तशब्देषु हलन्तशब्देषु केचन शब्दाः स्वीकृताः एतेषां शब्दानामेव प्रक्रिया भवति एतेषां शब्दानामेव परीक्षा भवति इति जातम् शब्दप्रक्रिया धातुप्रक्रियायामपि अस्माकं सम्पूर्णदशगणी आसीत् इदानीं सम्पूर्णदशगणी नास्ति केचन नाम चिताः धातवः सन्ति तनव एवं जायते मम पूर्वतनैः सम्पूर्णतया पठ्यते स्म अस्माभिः किं हलन्त नपुंसकलिङ्ग हलन्त स्त्रीलिङ्ग प्रकरणादिकं न पठितम् इत्युक्ते विद्यापीठे न पठितं मम गुरुणा निकटे पठितं न पठितं संस्थायां विषये वदामि मम गुरुणा निकटे पठितं जनालि परीक्षायां लिखितं तत्सर्वं जातं परन्तु अध्ययन प्रक्रियायाम् एवं भेदः जातः नाम अतः एवम् एतेषामेव अवसरः नास्ति स्वरस्य कः अवसरः तद्वक्तुं मया इष्टम् न ज्ञायन्ते अतः ते किं कुर्युः वस्तुतः न्यासः कैः पच्यते कैरपि पच्यते वा न्यासः काचिका एव न पच्यते वयं किञ्चित् कथं पुण्यवन्तः पुण्यशीलाः इति कृत्वा भवन्तः इतोपि पुण्यशीलाः इति कृत्वा अस्माकं पठितुम् अवकाशः न वस्तुतः अहं भवन्तः न सन्ति अहं किं वा पठामि अहं स्वयं पठामि चेदपि एवं न भवति बहु वयं सम्भूय चिन्तयामश्चेत् एवमेव भवति
कुत्रापि नास्ति मया न ज्ञायते भवतु प्रकृतमनुसरामः एवञ्च प्रकृते किं जातम् उपदेशे अनुदात्तत्वं नास्ति चेदपि कालान्तरे अनुदात्तत्वम् आगतमिति कृत्वा अत्रापि एकाच उपदेशानुदात्तात् इत्यनेन निषेधः स्यात् अतः तद्वारणाय उपदेशे इति एकाचः इत्यस्यापि व्यतिकरणविशेषणम् इति अङ्गीकर्तव्यमेव क्रुधातुः वस्तुतः धातुकार्ये प्रतिज्ञातः अतः कर्ता इति रूपं भवति इति अथवा त्रुचि इदानीं किं जातम् अत्र तृन्दुप्रत्ययः यदा क्रियते तदा तृन्दुप्रत्ययनिमित्तीकृत्य नीत्यादि नित्यमित्यनेन धातुस्वरः आदिदातः भविष्यति पूर्वं धातुपाठे अनुदात्तत्वेन प्रतिज्ञातोऽपि धातुः इदानीम् उदात्तः सञ्जायते आदि निमित्यादि नित्यमित्यनेन आदिदात्तविधानम् तेन किं भवति क्रू इत्यस्मात् परस्य तृच् प्रत्ययस्य इडागमनिषेधः न स्यात् तृ प्रत्ययस्य वा इडागमनिषेधः न स्यात् तत्र इडागमः स्यात् तदेव अग्रे आविष्करिष्यति इति उक्तम् अत्र न्यासे तु पुनः आगच्छति अयं विचारः तत्र पश्यामः अतः वोढा इति भवति लोपम् बह इत्यत्र न बह इत्यत्र आकारद्वयमस्ति खलु बकारोत्तरवर्ती आकारः हकारोत्तरवर्ती आकारः अनुदात्तत्वं कस्य अन्नासिकत्वं कस्य अस्ति हकारोत्तरवर्तिनः आकारस्य अनुदात्तः हकारोत्तरवर्ती आकारः अनुनासिकः अतः तस्य इत्संज्ञा इदानीं यस्य अनुदात्तत्वमात्रं न अनुबन्ध अनन्तरं अनन्तरं वा पूर्वं वा समस्या नास्ति अनुदात्तः अन्यः अनुनासिकः अन्यः अनुनासिकस्य अचः यस्य अनुदात्तत्वं एवम् अनुदात्तत्वं च अस्ति सः इति भवति इति इदानीं अनुदात्तनित आत्मनेपदम् इति सूत्रं खलु अनुदात्तनित आत्मनेपदं तस्य अर्थः कः अनुदात्तः इत् यस्य सः अनुदात्तेत् अनुदात्तः इत् इति कथनमात्रेणेव किं जातम् अनुनासिकः अपि सः भवेत् इति जातम् अनुदात्तस्य इत्संज्ञा नास्ति उपदेशे अजन्ना इत्यनेन अनुनासिकस्य अचः इत्संज्ञा उच्यते इति कृत्वा अनुदात्तीभूतस्य अनुनासिकस्य इत्संज्ञकस्य आत्मनेपदनिमित्तत्वम् उच्यते इत्संज्ञा निमित्तं कृत्वा इत्संज्ञा किं कथयति उपदेशे अजनुनासिक इति कथयति उपदेशे अजनुनासिक इति उपदेशे अनुनासिकः अच् इत्संज्ञां लभते उपदेशे अनुनासिकः अच् इदानीं यदि अनुनासिकत्वं न स्वीक्रियते तर्हि इत्संज्ञा तस्य अलभ्या इत्संज्ञा केवल अनुदात्तस्य इत्संज्ञां वयं कथञ्चिदपि आनेतुं न समर्थाः
किम् अपवादसूत्रम्? उपदेश अजन्नाश्रयित् आलस्यम् आलस्यम् आदिनिकुटः शप्रत्ययस्य चुटु लशक्वसन्धिते इमान्येव सूत्रम् इदानीम् इदानीम् उपदेश अजन्नाश्रय इति सूत्रं नास्ति। तदा वः प्रापणे इत्यत्र हकारप्रवृत्तिनः आकारस्य इत्संज्ञा कथम् अथवा एष वृद्धौ इत्यत्र धकारप्रवृत्तिनः आकारस्य इत्संज्ञा कथम्? उपदेशाचरणास्ते इति सूत्रं नास्ति। तर्हि केन सूत्रेण तत्र इत्संज्ञया भाव्यम्? तेनैव भवितव्यं तत्तु इत्संज्ञानिमित्तं भवति। इदानीम् अस्माकं प्रकृतप्रसङ्गः कः इत्युक्ते सेडनिव्यवस्था प्रसङ्गः। सेडनिव्यवस्थायां पुनः अनुदात्तशब्दः श्रुतः। इदानीम् अत्र अनुदात्तपदश्रवणेन इत्संज्ञा विरहितः अनुदात्तः एव प्राप्यः। यदि अत्रापि इत्संज्ञा सहितः दृश्यते तर्हि कर्ता इत्यत्र ऋकारः अनासिकः इत्संज्ञकः कृत्वा तस्य लोपः अपि स्यात्। गम्लुगतौ श्रुत्लुगतौ इत्यादि धातवः सन्ति तत्र लुकारः इत्संज्ञया अपहृतः। एवम् अत्रापि लुकारः इत्संज्ञा अपहृतः स्यात्। लक्ष्ये लुकारश्रवणमेव न स्यात्। पश्यन्ते इति एवम् इदानीं द्वितीयं परिज्ञानहेतुमः। प्रथमः हेतुः कः? गणपाठात् प्राप्तव्याः इति प्रथमः हेतुः। द्वितीयः हेतुः कः इत्युक्ते अत्र उक्तः अनिक्कारिकाः इति द्वितीयः हेतुः। अत्र अनिक्कारिकाः अत्र उच्यन्ते। कात्वनस्ताः द्वितीयहेतुः कः इत्युक्ते अनिक्कारिकाः। काः अनिक्कारिकाः इत्युक्ते अत्र पठ्यन्ते। न तत्र धातुपाठे क्वचित् धातुः तत्र पठितः। इदानीम् अनिक्कारिकाः किं कुर्वन्ति इत्युक्ते तत्र विद्यमानान् सर्वान् धातून् स्वीकृत्य ईडनि व्यवस्था अवगमनाय स्फुटं द्योतयन्ति। अतः अयं द्वितीयः हेतुः जातः। अनिक्कारिकारूपः हेतुः द्वितीयः। अप्रधानो वा? अयम् अप्रधानः कथं? प्रधानं निमित्तीकृत्य वर्तमानत्वात्। तर्हि अस्य तिरस्कारो भवतु वा इत्युक्ते अस्य तिरस्कारे पुनः सम्पूर्णस्य धातुपाठस्य पठने गौरवम्। इदानीम् अयं धातुः अनित्वा अयं धातुः अनुदात्तत्वेन प्रतिज्ञातो वा न वा इति ज्ञातुं वयं सर्वं धातुपाठं पठेम। तत्तं धातुं नाम पृथक् दृष्ट्वा पश्येम। तच्च गुरुभूतं कष्टास्पदम्। अतः अनिक्कारिकाः अत्र न्यस्ताः। यावान् कश्चित् स्वरान्तः अजन्तः अनिक् भवति इत्येतत् दृश्यताम् अवगम्यताम्। एवं तदेव आरम्भकक्षायाम् उक्तं। सर्वोऽपि धातुः स्वरान्तः धातुः अनिक् भवति। तदेव एवं सर्वोऽपि स्वरान्तः धातुः सर्वोऽपि अजन्तः धातुः अनिक् भवति। अनिक् भवति औत्सर्गिकः नियमः। न अस्मात्
तदेव इदमेव अस्माभिः बहुकालात् पूर्वं दृष्टम् अनिट् इत्यस्य न इट् यस्मात् सः अनिट् इति विग्रहः कर्तव्यः इति बहुकालात् पूर्वम् अस्माभिः चिन्तितं प्रायः भवन्तः स्मरेयुः वा न वा न ज्ञायते समासप्रकरणवेलायां तस्मात् पूर्वं वा अस्माभिः चिन्तितम् इदानीं नाम पञ्चम्यन्त समासः इति षष्ट्यन्तसमासः भवितुं नार्हति इति गतकक्षायाम् इदं चिन्तितम् अत्र न्यासः अस्माकं प्रमाणं तत्र प्रमाणं नास्ति इति कृत्वा मया नाम एवं भवति इति दृश्यते परन्तु अस्य प्रमाणम् अन्वेषणीयमिति उक्तं स्यात् अहं तथैव स्मरामि इदानीम् अत्र प्रमाणं लब्धम् इदानीम् अत्र बहवः बहुना प्रमाणानि लब्धानि बहु अग्रे अन्यः उत्तमः विचारः आगच्छति बहवः उत्तमविचाराः सन्ति तत्र कश्चन विचारः अत्सन्धि इति किञ्चित् पदमस्ति अत्सन्धि प्रकरणम् इति अस्ति तत्र अत्सन्धि इति पदम् असाधुपदम् इति कश्चन विचारः प्रवृत्तः तदपि अस्माकम् अष्टाध्यायीवेलायां दृष्टं बहुवारमपि चिन्तितम् अत्सन्धि अचस्सन्धिः अत्सन्धिः इति विग्रहः तत्र क्लेशः कः इत्युक्ते अच्चु इत्यत्र चोकुः इत्यनेन कुत्वं स्यात् इति प्रश्नः सन्धिः इत्यत्र सकार जल्पर्कत्वम् अस्ति इति कृत्वा सकाररूप जल्पर्कत्वम् अस्ति इति कृत्वा अच् इति चकारस्य चोकुः इति सूत्रेण कुत्वं भवितव्यमेव इति प्रश्नः तस्य समाधानं मया इतः पूर्वमपि उक्तं समाधानं किम् उक्तम् अतः अत्सन्धि प्रकरणम् इति न वक्तव्यं परसन्धि प्रकरणं निश्चयेन वक्तव्यम् इति किञ्चित् समाधानं तद् मया प्रमाणमस्ति तस्यापि प्रमाणमस्ति अहं स्वेच्छया न वदामि यदि वदामि तर्हि कथयामि मम अत्र स्वेच्छया मम अतः किञ्चित् जागरूकः भवन्ति इति वदामि तस्यापि अत्सन्धि प्रकरणमिति एवम् अत्र एव वृद्धिराजेति एवं तत्रापि कुत्वं भाव्यं कुत्वेन भाव्यम् इति विचारः समानाकारविचारः तत्रापि आगतः एवञ्च तत्र समाधानम् उक्तं तत्र समाधानं किम् उक्तं महोदयः वदति वा छान्दोवत् सूत्राणि भवन्ति इति उक्तं नाम आयस्मयादीनि छन्दसि आयस्मयादीनि छन्दसि इति कृत्वा इदं आयस्मयादिषु इदं योज्यते तेन अत्र भक्तं भवति परत्वं नास्ति इति कृत्वा कुत्वं नास्ति इति समाहितम् किं समाहितम् इत्युक्ते जस्तुं उद्धिरादे जदेर्मणः इति सूत्रक्रमः अस्ति संहितावेलायां कथं पठ्यते उद्धिरादे जदेर्मणः इति पठ्यते उद्धिरादै जदेर्मणः इति उद्धिरादै इति जस्तुम् अस्ति उत्तमं तत्र कुत्वं किमर्थं नास्ति इति प्रश्नः जस्तुम् अस्ति तर्हि कुत्वं किमर्थं नास्ति इत्युक्ते कथम् उक्तम् अत्र धात्वम् अस्ति इति कृत्वा अत्र पदत्वं नास्ति इति कृत्वा कुत्वं नास्ति इति समाधानम् धात्वं पदत्वं नास्ति कथं नास्ति इत्युक्ते अयस्मयादीनि छन्दसि इति छन्दसि अयस्मयादीनि भसंज्ञा पदसंज्ञान्यपि लभन्ते अयस्मया इत्यादि पदानि भसंज्ञां पदसंज्ञां च लभन्ते एवञ्च अत्र भसंज्ञा अस्ति पदसंज्ञा नास्ति इति तत्र समाधानम् उक्तं यदि भसंज्ञा अस्ति तर्हि जस्मपि कथं भवति जस्मात् परसंज्ञा भसंज्ञा अस्ति पदसंज्ञा नास्ति इत्युच्यते तदा जस्तं न स्यात् कुत्वं यथा न भवति तथा जस्त्वमपि न भवेत् खलु इत्युक्ते विचित्रसमाधानं जस्दृष्ट्या पदसंज्ञा अस्ति कुत्वदृष्ट्या भसंज्ञा अस्ति इत्युक्ते उभयसंज्ञानि भवन्ति समानाकारत्वेन कृष्णमेषः इदं सर्वं शास्त्रीयमेव अयस्मयादीनि छन्दसि इत्यनेन किमुच्यते भसंज्ञा परसंज्ञा उभयमपि भवति इत्युच्यते छन्दसि वेदे भसंज्ञा पदसंज्ञा अपि भवति इत्युच्यते छन्दवत् सूत्राणि भवन्ति इति कृत्वा उद्धिरादि इत्यपि छन्दः अतः एवं कथं तत्र युज्यते इत्येकमस्ति अत्र प्रकृते अत्सन्धिः समानाकारत्वेन कृष्णमेषमहोदयैः उक्तरीत्या स्मृतम्
भगवतः अनुग्रहात् मया अपि तत् किञ्चित् स्मृतं। बहु वर्षाणि जातानि तत् पठित्वा, महान् कालः व्यतीतः। भवतु। एवञ्च उत्तमम् उत्तमम्। एवञ्च प्रकृते अत्सन्धिः इत्यत्र कुत्र नास्ति, किमर्थं नास्ति, अत्र अयस्मदादीनि इति छान्दसत्वः नास्ति इति वक्तुं न शक्यते। अत्सन्धिः इति छन्दः नास्ति। तर्हि अस्य समाधानं किम् उक्तम् इत्युक्ते, एकं समाधानम् अत्सन्धिः इति असाधुपदम् इति एकं समाधानम्। अतः स्वसन्धिप्रकरणम् इति वक्तव्यम् इति एकं समाधानम्। अन्यत् समाधानम्, उत्तमं समाधानम् अत्र न्यासे उक्तं, प्रायः अग्रे आगच्छति। मया ನಮ್ಮ ಕಾಂತರಪಡಿ ಹುಡುಕೋ ಇಲ್ಲ ಮುಂದೆ ಕೂಸಿದ್ದೀವಿ ಹೊರಮಯ ಮಯ ಉಚ್ಯತೆ ಅದು अग्रे वस्तुतः अयं नाम पठनानन्तरम् उत्तमतया मम कृते स्थितः, अतः मया उच्यते। अग्रे पूर्वमेव उच्यते। अस्य समाधानम् अत्र किम् उक्तम् इत्युक्ते, नाम कुत्वम् अनित्यं, चोकुः इति सूत्रेण निहितं कुत्वम् अनित्यं तन्न भवति। कुत्वम् अनित्यं, कथम् अनित्यत्वं, तस्य प्रमाणं किम् इत्युक्ते अल्पाक्षरम् इति सूत्रं प्रमाणम्। बहुच नाम बहुच परस्तात्तु अल्पाक्षरम् इति प्रयोगाः सन्ति। अल्पाक्षरम् इत्यत्र कुत्रं नास्ति। अतः नाम अल्पाक्षरम् इत्यादि निर्देशैः इदं कुत्वम् अनित्यम् इति उक्तम्। अनित्यम् इति कृत्वा प्रकृते अत्सन्धिः इत्यत्रापि नास्ति। एवमेव प्रकृते एकाच्त्वम् इत्यत्र विचारः। एकाच्त्वं तत्रैव कुत्र इत्युक्ते भूर्णोः नुवद्भावः यङ् प्रसिद्धिः प्रयोजनम् इति उक्त्वा नुवद्भावः वक्तव्यः, तस्य एकाच्त्वम् इति प्रयोगः अस्ति तत्र। एकाच्त्वम् इत्यत्र चकारस्य कुत्वं किमर्थं नास्ति इति शङ्का आशङ्किता। एकाच्त्वम् इत्यत्र चकारः पदान्ते अस्ति इति कृत्वा तत्र कुत्वेन भाव्यं, कुत्वं किमर्थं नास्ति इति शङ्काम् आशङ्क्य तस्य समाधानत्वेन इदमुक्तं। कुत्वम् अनित्यं, तस्य अल्पाक्षरम् इति प्रमाणम् इति न्यासे उक्तम्। भवतः अग्रे वक्ष्यमाणः विचारः पूर्वमेव कृतः। वस्तुतः उत्तमः विचारः मम हृदि स्थितः इति कृत्वा अहं किञ्चित् पूर्वमेव उक्तवान्। एवञ्च प्रकृतमनुसरामः पुनः विलम्बेन। సౌండ్ రాజనా ఇందులో రావడానికి ఇందులో పెట్టాను. ఇందులో ఏమైందో మళ్ళీ సెట్టింగ్స్ మార్చాలి. అయ్యో भवत्यः वदन्तु। अत्र मम माता पृच्छति। इमास्तु सेटः प्रवदन्ति तद्विदः इति कारिकायामस्ति। प्रथमम् उत्सर्गतया सर्वोऽपि स्वरान्तः धातुः अनिर्भवति इति प्रतिज्ञाया तस्य अपवादान् वदति। इमास्तु सेटः प्रवदन्ति तद्विदः इत्यनेन एवम् अग्रे अग्रे आदन्तं रुदन्तम् इत्यादि सत्यम्। आम् एवम् अत्र इदं किञ्चित् विचारणीयम्। अनिट् पदस्य विग्रहः कथम् उक्तः? न अनिट् पदस्य न इट् यस्य न इट् अस्मात् न इट् अस्मात् इति पञ्चम्यन्तम् उक्तं। तत्र अत्र सेट् इत्यत्र किम् उक्तं? इटा नाम अत्र बहुव्रीहिः, तत्रापि बहुव्रीहिः। इटा सह वर्तमानं च पौर्वापर्य साधारण्येन इति कृत्वा अत्र क्लेशः नास्ति। भवतीभिः इदं गृहीतं वा? इदानीं बहुव्रीहिः, तावपि बहुव्रीहिः। तत्र
किमस्ति इटा सेट् सेट् नाम किम् इटा इटा सह इटा सह वर्तन्ते अथवा वर्तते सेट् इति वदामः इति कृत्वा इटा सह वर्तते सेट् इटा सह वर्तते अनिट् नाम किम् अनिट् नाम किम् न अस्मात् इत् अस्ति इदानीं तत्र अस्मात् इति तृतीयपक्षमेव पञ्चम्यन्तं स्वीकृतम् अत्र इटा सह वर्तते इति तृतीयान्तं स्वीकृतम् इटा सह वर्तते इटा सह वर्तते इटागमः कुत्र अस्ति आर्धधातुकप्रत्ययस्य अस्ति इडागमः आर्धधातुकप्रत्ययस्य अस्ति तस्य तेन सह वर्तनं धातोरस्ति वर्तनं नाम स्थितिः वर्तनं ऋतु वर्तने वर्तनं नाम स्थितिः विद्यमानता तेन सह आर्धधातुकप्रत्यय आगमभूतेन इकारेण सह अवस्थानं स्थितिः धातोः अस्ति अतः अयं सेट् धातुः इति व्यवहारः अस्ति अत्र तेन सहेति तुल्ययोगे इति तेन सह इति सूत्रे तृतीयान्तं प्रतिज्ञातं तत्र स इटा सह वर्तते इत्यर्थे तेन सहेति तुल्ययोगे इति सूत्रेण समासः तेन सह तेन इत्यत्र तृतीयान्तं तत्र निमित्तम् अतः तृतीयान्तेन विग्रहः अत्र उक्तः तृतीयान्तेन उभयोः अवस्थानं नाम प्राप्तं इकारेण सह वर्तमानत्वम् इत्युक्ते उभयोः अस्ति धातोः अस्ति आर्धधातुकप्रत्ययस्यापि अस्ति इडागमः क्रियते कस्य क्रियते आर्धधातुकप्रत्ययस्य क्रियते अतः तेन सह वर्तमानत्वं नाम धातोः प्रत्ययस्य च उभयोः समानम् अतः तेन साहित्यमस्ति तेन साहित्यमस्ति इति कृत्वा तदेव मया तद्वक्तुमेव इदानीं मया आरब्धम् अनिट् नाम तत्र अस्मादिति पञ्चम्यन्तं स्वीकृतं विग्रहे परन्तु अत्र किं जातं ते इटा सह वर्तते इति स्वीकृत्य साहचर्यं कथं साहित्यं कथम् इत्युक्ते आर्धधातुकप्रत्ययस्य नाम प्राधान्यं साहित्यमस्ति इटा अर्थप्राधान्यं शब्द अप्राधान्यं शब्दप्राधान्यम् अर्थ अप्राधान्यम् इति तत्र भेदः अस्ति तदेव पित्रा सह पुत्रो गच्छति विवाहादिषु इत्युक्ते पित्रा सह पुत्रो गच्छति इत्यत्र पितुः शाब्दप्राधान्यं पुत्रस्य अर्थप्राधान्यम् इति उच्यते पितुः शाब्दप्राधान्यं पुत्रस्य अर्थप्राधान्यम् एवं खलु तदेव उत्तमम् पदार्थः एवं भवति अत्र उभयोः प्राधान्यमस्ति परन्तु किं निमित्तं किं द्वारा प्राधान्यम् इति विचारः एवञ्च अत्र किं जातम् इटा सह वर्तते इत्युक्ते सहपदेन किं ग्राह्यम् इति विचारः इटा सह वर्तनम् उभयोः अस्ति धातुः अस्ति प्रत्ययस्यापि अस्ति आर्धधातुकप्रत्ययस्यापि अस्ति एवञ्च इदानीं इटा सह वर्तनं कस्य इदानीं स्वीक्रियते प्रत्ययस्य इदानीं तदेव शब्दतः प्राधान्यम् अर्थतः प्राधान्यं स्वीकृत्य अत्र नाम भेदः भवति अत्र अर्थतः प्राधान्यमेव धातुः अत्र सेट् पदेन स्वीकृतः सेट् कः इत्युक्ते आर्धधातुकप्रत्ययः इति वदेमः
सेत् नाम किम् इत्युक्ते आर्धधातुकप्रत्ययः इति वदेम परन्तु इति वदे परन्तु तेन तः सेत् कः इत्युक्ते धातुः भूधातुः भूतविषधातुः सेत् कः वयं व्यवहारः इत्युक्ते इतः सः वर्तते इत्यत्र साहित्यस्य आत्मप्राधान्यमेव स्वीकृत्य धातुः अन्यपदार्थत्वेन स्वीकृतः इति कृत्वा आत्मप्राधान्यमत्र नास्ति परन्तु तत् सादृश्यं तु अस्ति अन्यथा सेत् कः इदानीं उदाहरणमस्ति तस्मै सस्या सभार्याय गोत्रे उत्तरदेशीयः इत्यादि श्लोकः अत्र लोक्ष्ये तत्र सभार्यः इति शब्दः सभार्यः कः इत्युक्ते भार्यया सहितः सभार्यः भार्यया सहितः इत्युक्ते कः पतिः भर्ता भार्यया सहितः भर्ता भार्यया सहितः इत्यत्र भार्यया सहितः इत्युक्ते भार्यया साकं पुत्रस्यापि भवति साहचर्यं भवति साहित्यम् उपदेशक्रिया वा भोजनक्रिया वा साहित्यं तु भवति यदि सर्वे मिलित्वा नाम खादन्ति अथवा उपविशन्ति रटिकः अपि भवति तस्य वारणं प्रकारान्तरेण भवति परन्तु प्राप्तिरस्ति न इदानीं रटिकः सारथिरस्ति सारथिना साकं दिलीपः सुदर्शनया साकम् आश्रमं जगाम इत्यस्ति सारथिं पार्श्वे संस्थाप्य अश्वस्य पार्श्वे संस्थाप्य गतवान् अथवा तस्य समीपे धनुः अस्ति अथवा अन्य पदार्थाः सन्ति फलानि सन्ति एवं बहूनि सन्ति इदानीं भार्यया सहितः इत्युक्ते भार्या साहित्यं केवलं शास्त्रमेव अस्ति वा भार्या शब्दस्य महिमा भार्या शब्दमहिम्ना वयं तस्य अन्ते निर्णयं कुर्मः परन्तु प्राप्तिः तु कस्य वस्तु एव अस्ति वा भार्या शब्द भवतु परन्तु शब्दमहिम्ना तथा तत्र वार्यते तत्र शब्दः कारणं शब्दस्य महिमः कारणं परन्तु प्राप्तिस्तु सर्वेषां भवति भार्या सहितानां सर्वेषां भवति भवतु भार्याशब्दमहिमा अङ्गीक्रियते भार्याशब्दमहिमानं वयं न तिरस्कुर्मः परन्तु भार्याशब्दमहिम्नः अनया पूर्वम् अन्येन प्राप्यते न भवति भार्याशब्दमहिम्ना अन्ये वार्यते इति तर्हि तत्र सपुत्रः सभार्यः इत्यादि पुत्रशब्दमहिमा अथवा पितृशब्दमहिमा भार्याशब्दमहिमा तथा अस्ति परन्तु तथा त्यक्त्वा अन्यत् पदं स्वीकुर्मः तत्र कथं भवति सपुस्तकः सशरचापः इत्यस्ति सशरचापः सपुस्तकः सकमण्डलुः इत्यादि पदानि सन्ति तर्हि सपुस्तकः इत्यादिषु पुस्तकेन साहित्यं तस्यैव अस्ति वा अन्येषां नास्ति वा इदानीम् अत्र महिमापि नास्ति अत्र शब्दमहिमा नास्ति अत्र एव वक्तुं न शक्नुमः एवं खलु यत्किञ्चित् भवेत् भवेत् इदानीं त्रिपुटे तथा व्यापकं एतत् नाम इदासः प्रत्ययः नास्ति परन्तु धातुः इति जातं प्राप्तिस्तु धातोः प्रत्ययस्याप्यस्ति परन्तु अत्र प्रत्ययो नास्ति धातुरेव इति
आवृत्तिः कथं भवति इति इतोपि चिन्तयेम। न शक्यते, अतः तेन सहेति तुल्ययोगे तदेव तेन सहेति अन्यसूत्रं नास्ति। सहपदस्य बहुव्रीहिसमासार्थं नास्ति। अन्यपदार्थम् अस्ति, बहुव्रीहिसमासार्थम् इदमेव सूत्रम्। एतमेव इत्युक्ते तेन सहेति तुल्ययोगे शास्त्रीयप्रमाणे अग्रे गतं। पूर्वसूत्रं किमस्ति? भवतु वयं न तथा तत्र मध्ये तत्र किं सन्ति द्वितीया सर्वं बुद्धौ भवेत्। तत्र तेनेरूपे तेन सहेति तुल्ययोगे साध्यत्वं इति सूत्राणि तत्र सन्ति। लिङ्गामान्यन्तराले तत्र तेनेरूपे तेन सहेति तुल्ययोगे तत्र तेनेरूपे